వాళ్ళు తెలుసు. రాదు గురుగారు నమస్కారం. నమస్కారం అండి. నమస్కారం. పట్టుకుంటాను మీరు కాల్. నమోస్వనంతాయ సహస్రమూర్తయే సహస్రపాదాక్షి సహస్రనామ్యే పురుషాయ శాస్త్రతే సహస్రకోటి ఫలం పురుషమాత్మదేవం क्षेमकृश्चिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छस्वङ्गस्य दानन्दो नन्दे ज्योतिर्गणेश्वरः निहितात्मा विधेयात्मा सत्ये निश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरमीशः शाश्वतः स्थिरः भूषयो भूषणो मोतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशमुर्विष्णो वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः सर्वः सर्वप्रियस्तोत्रं स्तुतिस्तोतारणं प्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सत्कृतिस्सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामनः भूतावासो वासुदेवः सर्वासुदेवयो नरः दर्पणो दुःखो दुःखयो तावराजितः विश्वमूर्तिर्महामूर्तिर्मूर्तिमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः